वृणीमहे। अथ पुरुषसूक्तम्। ॐ तच्छं योरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठत् दशाङ्गुलम्। पुरुष एवेद्गुं सर्वं यद्भुतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति। एतावानस्य महिमा अतो जायागुंश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदयपुरुषः पादोऽस्येहा भवात् पुनः। ततो विश्वं व्यक्रामत् शासनानशनेऽभि। तस्माद् विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः। यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासिदाजम् ग्रीष्म इद्मः शरद्धवीः। सप्तास्यासन् परिधयः त्रिसप्तः समिधः कृताः। देवा यद्यज्ञं तन्वाना अबध्नन् पुरुषं पशुम् तं यज्ञं बहिर्षि प्रोक्षन् पुरुषं जातमग्रतः। तेन देवा अयजन्त साध्या ऋषयश्च ये। तस्माद्यज्ञात् सर्वहुतः संभृतं पृषदाज्यम्। पशुपुंस्ताभुंश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये। तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे। तस्मात् यजुस्तस्मात् जायत तस्मादश्वा अजायन्त ये केचोभयादतः। गावोह जज्ञिरे तस्मात् जाता अजावयः। यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावुरुपादावुच्यते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः उरु तदस्य यद्वैश्यः पब्ध्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽधं समवर्तत। पब्ध्यां भूमिर्दिशः श्रोत्रात् तथा लोकाहुम् अकल्पयन्। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते। धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः। तमेवं विद्वान् मृत इह भवति नान्यः पन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्। तेह नाकं महिमानः सचन्ते यत्र पूर्वे साधा सन्ति देवाः। अभ्यः सम्भुतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि। तस्य त्वष्टा विदधद्रुपमेति तत्पुरुषस्य विश्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात्। तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय।
प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचिनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं मनिषान् अमुं मनिषान् सर्वं मनिषान् ॐ शान्ति शान्ति शान्तिः। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमानित्यं विश्वन्नारायणं गुंहरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरघुं शाश्वतघुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते हे श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययगुं कविगुं समुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतिकाशगुं हृदयश्चाप्यधोमुखम् अधोनिष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततघुं शिलाभिस्तूलम्बत्याकोशसन्निभम् तस्यान्ते सुशिरघुं सूक्ष्म तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्ची विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तीर्यगूर्ध्वं मधश्चायी रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलं मस्तकाः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः निलतो यदमध्यस्थाद्विद्युल्लेखेव भास्वरा निवारशुकवत्तन्वी पीता भास्वत्यणुपमा तस्याः शिखायां मध्ये परमात्मा व्यवस्थितः स ब्रह्मः स शिवः स हरिसेन्द्रः सोऽक्षरः परमस्वराटे ऋतघुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।
विष्णु सूक्तम ऋग्वेद के विभिन्न मंडलों के मंत्रों का एक संग्रह है। यह बहुत ही दुर्लभ मंत्र और सूक्त है। विष्णु का आशीर्वाद पाने के लिए, अच्छे विचार प्राप्त करने के लिए, अच्छी संतान पाने के लिए पहले 3 सूक्त, अपार धन संपदा, सुख समृद्धि और हमारी जो भी इच्छा हो उसे प्राप्त करने के लिए 4था सूक्त, 5वां और 6ठा सूक्त हमारे जीवन में धन और सुख सुविधाएं प्राप्त करने के लिए है। विष्णोनुकं वीर्याणि प्रवोचय्य पार्थिवानि विममे रजांसि यो अस्कभायदुत्तरं सधस्थं विचक्रमाणस्त्रेधोरुगायः प्रतद्विष्णुस्तवते वीर्येण मृगो न भीमकूचरो गिरिष्ठाः यस्योरुषु 3 विक्रमाणेष्वधिक्षियन्ति भुवनानि विश्वा प्रविष्णवे शूषमेतु मन्मग्गिरीक्षित उरुगायाय वृष्णे य इदं दीर्घं प्रयातं सधस्थमेको विममे 3भिरित्पदेभिः यस्य 3 मधुना पदान्यक्षीयमाणा स्वधया मदन्ति य उत्त्रिधातु पृथिवीमुतद्यामेको दाधार भुवनानि विश्वा तदस्य प्रियमभिपाथो अश्चानरो यत्र देवयवो मदन्ति उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्साह तावां वास्तु न्युष्मसि गमध्यै यत्र गावो भूरि शृङ्गा अयासाः अत्राहत दूरुगायस्य वृष्णः परमं पदमवभाति भूरि प्रवक्पान्तमन्धसो धियायते महेशूराय विष्णवे चार्चत यासानूनि पर्वतानामदाभ्यामहस्तस्थतुरर्वतेव साधुना त्वेषमित्था समराणं शिमीवतोरिन्द्रा विष्णुसुतपावा आमुरुष्यति यामर्त्याय प्रतिधीयमानमित्कृशानोरस्तु रसनामुरुष्यथाः ता इं वर्धन्ति मह्यस्य पौंस्यन्नि मातरा आनयति रेतसे भुजे दधाति पुत्रो वरं परं पितुर्नाम 3यमधिरोचने दिवः तत्तदिदस्य पौंस्यं गृणीमसि नत्स्य त्रातुरघृकस्य मिळ्हुषाः यः पार्थिवानि 3भिरिद्विगामभिरुक्रमिष्टोरुगायाय जीवसे 2 इदस्य क्रमाणे स्वर्दृशो भिख्याय मर्त्यो भुरण्यति 3यमस्य न किरादधर्षति वयश्च न पतयन्त पतत्रिणाः 4भिः साकन्नवतिं च नामभिश्चक्रन्न वृतं व्यतिं रवि विपत बृहच्छरीरो विमिमान ऋक्वाभिर्युवा कुमार प्रत्येत्याहवम् भवा आमित्रो न शेव्यो घृतासूतिर्विभूतद्युम्न एवया उत्सप्रथा आह अधाते विष्णो विदुषा आचिदर्घस्तोमो यज्ञश्च राध्रो हविष्मता यः पूर्व्याय वेधसे नवीयसे सुमज्जानये विष्णवे ददाशति यो जातमस्य महतो महिब्रवत्से दुश्रवो
व्यसत तमुंस्तोतार पूर्व्यैन् यथा आविदर्तस्य गर्भं जनुषा आपिपर्तन आस्य जानन्तो नाम चिद्विभक्तनमहस्ते विष्णो सुमतिं भजामहे तमस्य राजा वरुणस्तमश्विना क्रतुमः सचन्तमारुतस्य वेधसाः दाधार दक्षमुत्तममर्हवीदं व्रजं च विष्णुः सखीवाम् अपोर्णुते आयो विवाय सचथाय दैव्य इन्द्राय विष्णुः सुकृते सुकृत्तरः वेधा अजिन्वत्रिषधस्थ आर्यामृतस्य भागे यजमानमाभजत संवां कर्मणा समीशाहिनो मिन्द्रा विष्णु अपस्पारे अस्य जुषेथान्यज्ञन्द्रवीणं च धत्तं मरिष्ठैर्नः पतिभिः पारयन्ता या विश्वासाञ्जलितारा आमतिनामिन्द्रा विष्णु कलशा सोमधाना प्रवाङ्गिरस्य मा आना अवन्तु प्रस्तोमा आसो गियमा आनासो अर्कैः इन्द्रा विष्णु मदपति मदानामा सोमय्यातन्द्रवीणो दधाना संवां मञ्जन्त्वक्तुभिर्मतीनां संस्तोमां शस्यमानां स उक्थैः आवामश्वा आसो अभिमातिशाह इन्द्रा विष्णु सधमादो वहन्तु जुषेथां विश्वाहवेनामतीनामुपब्रह्माणि शृणुतङ्गिरो मे इन्द्रा विष्णु तत्पनय्यायं वा सोमस्य मदा उरुचक्रमाथे अकृणुतमन्तरिक्षं वरीयो प्रथतं जीवसेनो रजांसि इन्द्रा विष्णु हविषा वावृधानाग्रा अध्वाना नमसारात हव्या घृता आसुति द्रवीणस्धत्तमस्मे समुद्रस्थः कलशः सोमधानः इन्द्रा विष्णु पिबतं मध्वो अस्य सोमस्य दस्रा जठरं पृणेथाम् आवामन्धांसि मदिराण्यग्मन्नुपब्रह्माणि शृणुतं हवं मे उभाजिज्ञथुर्न परा आजयेथेन परा आजिज्ञे कतरश्च नैनो ओहो इन्द्रश्च विष्णो यदपस्पृधेथां त्रेधा सहस्रं वीतदैरयेथाम् परो मात्रया तन्वा आवृथा ननते महित्वमन्वश्नुवन्ति उभे ते विद्म रजासि पृथिव्या विष्णो देवत्वं परामत्स्य वित्से न ते विष्णो जायमानो न जातो देवा महिं न परमन्तामाप उदस्तभ्नानाकमृष्वं बृहन्तदाधर्थ प्राचिङ्ककुभं पृथिव्याः ईरावती धेनुमतीः भूतं सूयवसिनी मनुषे दशस्या व्यस्तभ्ना रोदसी विष्णवे ते दादर्थ पृथिवीमभितो मयूखैः उरयज्ञाय चक्रथुर्लोकं जयन्ता सूर्यमुषा सम्मग्निम् दासस्य चिद्वृषशिप्रस्य माया जघ्नथुर्नरा पृतनाज्येषु इन्द्रा विष्णु द्रुम्हिता शम्बरस्य नवपुरो नवतिं च श्नथिष्टम्
शतं वर्जिनः सहस्रं च साकं हथो अप्रत्यसूरस्य वीरान् इयं मनीषा बृहति बृहन्तो रुक्रमा तवसा आवर्धयन्ति ररेवां स्तोमं विदथेषु विष्णो पिन्वतमिषो वृजनेष्विन्द्र वषट्ते विष्णवास आकृणोमि तन्मे एजुषस्य शिपिविष्टहव्यम् वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पात स्वस्तिभिः सदा नः नूमर्तो ओदयते स निःशन्यो विष्णव उरुगायाय दाशात प्रयस्सत्रा मनसाय जात एतावन्तन्नर्यामाभिवा आसात त्वं विष्णो सुमतिं विश्वजन्यामप्रयुतामेव यावो मतीन्द्राः पर्चो यथा आनः सुवितस्य भूरेरश्वा आवतः पुरुश्चन्द्रस्य रायः त्रिर्देव पृथिवीमेष एतां विचक्रमेष तर्चा सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेषं हस्य स्थवीरस्य नाम विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयो जनास उरुक्षितिं सुजनीमाचकार प्रतत्ते अद्य शिपिविष्टनामार्यशंसामि वयुनानि विद्वान् तन्वा गृणामि तव समतं व्यांशयन्तमस्य रजसः पराके किमित्ते विष्णो परिचक्षं भूत्वा यद्वा वक्षे शिपिविष्टो अस्मि मा वर्पो अस्मदपगुह एतद्यदन्यरूपः समीथे बभूथ वषट्ते विष्णवास आकृणोमि तन्मे एजुषस्व शिपिविष्टहव्यम् वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पात स्वस्तिभिः सदा नः श्री सुक्तम। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कासोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुत्वपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रेयतां यशः
कर्दमे प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि चित्रितवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्वहम् सूक्तं पञ्चदशर्च च श्रीकामः सततं जपेत् पद्मानने पद्म उरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्मक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामाश्च देहि मे पद्मानने पद्मविपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्वम् पुत्रपौत्रं धनं धान्यं हस्ताश्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु मे वैनतेय सोमं पिबतु वृतः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं मह्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्ति शान्ति शान्तिः भूमिर्भुम्नाद्यौर्वरिणां तरिक्षं महित्वा उपस्थेते देव्यदीतेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौ पुष्णिरक्रमीदसनं मातरं पुनः पितरं च प्रयं स्तुवः त्रिगुंशद्धां विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युग्भिः अस्य
पत्नीं महिं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् महिं देवीं विष्णुपत्नीमजुर्यां प्रतीचीमेनाहुं हविषाय जामः त्रेधा विष्णुरुरुगायो विचक्रमे महिं दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैति श्रव इच्छमाना पुण्यघ्नं श्लोकं यज्जमानाय कृण्वति ॐ शान्ति शान्ति शान्तिः ॐ अथ दुर्गा सूक्तम् ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुश्च पृथ्वी बहुला न उर्विभवातोकायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् कृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमिड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः अथ प्रातः सूक्तम् ॐ प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रं हुवेम प्रातर्जितं भगमुग्रं हुवेम वयं पुत्रमदितेयो विधर्ता आध्रश्चिदं मन्यमानस्तु रश्चिद्राजाचिदं भगं भक्षित्याः भगप्रणेतर्भगसत्यराधो भगे मां धियमु
रोषसो नमन्तदधिक्रावेव शुचये पदाय अर्वाचिनं वसुविदं भगन्नो रथमिवाश्वावाजिन् अवाहन्तु अश्वावतिर्गोमतिर्न उषासो वीरवतिः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपिनायुयं पात स्वस्तिभिः सदा नः यो माग्ने भागिनं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽधमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासमा शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भुरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः ॐ मेधा देवी जुषमाणा न आगाद्विशाचि भद्रा सुमनस्य माना त्वया जुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदधे सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्व द्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विनावुभावा धत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीं मेधा सरस्वती सा मां मेधासुरभिर्जुषताहुं स्वाहा आमां मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सा मां मेधासु प्रतिकाजुषन्ताम मयि मेधा मयि प्रजा मय्यग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु ॐ हिरण्यवर्णा शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्निं या गर्भं दधीरे विरूपास्तान आपश्य गुंस्यो ना भवन्तु या सागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यं जनानां
मधुश्च्युतशुचयो या पावकास्तान आपश्यगुंस्यो न भवन्तु यासां देवादिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीपयसोन्दन्ति शुक्रास्तान आपश्यगिंस्यो न भवन्तु शिवेन मा चक्षुषा पश्यता पश्यिवया तनुवोपस्पृशतत्वचं मे सर्वागुं अग्निगुं रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्त पवमानः सुवर्जनः पवित्रेण विचर्षणीः यः पोतास पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत पवित्रेण पुनाहि मा शुक्रेण देवदिद्यत अग्ने कृत्वा क्रतुगुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनिमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात यस्यै बह्विस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयज्ञस्यां पतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रुभिः वरशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानिरध्येति ऋषिभिः संहृतघुं रसं सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना पावमानिर्यो अध्येति ऋषिभिः संहृतघुं रसं तस्मै सरस्वती दुहे क्षीरघुं सर्पिर्मधुदकं पावमानी स्वस्त्ययनीः सुदुगाही पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतघुं हितं पावमानिर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्धयन्तु नः देवीर्देवैः समाभृतः पावमानी स्वस्त्ययनीः सुदुघाही घृतश्च्युतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतघुं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोऽध्यामगुं हिरण्मयं
तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीतिसह मा पुनातु सोमस्वस्त्या वरुणः समीचा यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मूर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथाचनः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पति सविता च पुनन्तु पुनः पुनः नमोऽग्नये एप्सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽभ्यः यदपाङ्क्रूर्यै यदमेध्यं यदशान्तं तदपगच्छतात् अत्याशनादतिपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आह्यवमर्षतु सोऽहं पापो विरजो निर्मुक्तो मुक्तकिल्बिषः नाकस्य पृष्ठमारुह्य गच्छेत् ब्रह्मस लोकताम् यश्चाप्सु वरुणस्य पुनात्वघमर्षणः इमं मे गङ्गे यमुने सरस्वति शुतुद्रिस्तोमघुंसचतापरुष्णिया असिक्निया मरुद्वृधे वितस्तयार्जीकीये शृणुयासु शोमया ऋतं च सत्यं चाभीद्धात् तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्या चन्द्रमसौ धाता यथा पूर्वमकल्पयत दिवं च पृथिवीं चान्तरिक्षमथो सुवः यत्पृथिव्यागुं रजस्वमान्तरिक्षे विरोदसी इमागस्तदापो वरुणः पुनात्वघमर्षणः पुनन्तु वसवः पुनातु वरुणः पुनात्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतां लोकानेष मृत्यो हिरण्मयम् द्यावा पृथिव्योर्हिरण्मयगुं सद्यश्रितगुं सुवः स नः सुवः सगुं शिशाधि आर्द्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहं
अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णीस्तेनो भ्रूणः गुरुतल्पगः वरुणोपामघमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुं रोदयस्व प्रवदन्ति धीरा आह आक्रान् समुद्र प्रथमे विधर्मं जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत् सोमो वावृधे सुवान इन्दुः ॐ अथ ब्रह्मणस्पतिसूक्तम् ॐ ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयं जजिह्वा विश्वत्तद्भद्रं यद्वन्ति देवाः बृहद्वदेम विदथे सुविराः स इमं सत्येभिः सखिभिः सुजद्भिः गोधाय संविदनः सैदत्र दत् ब्रह्मणस्पतिर्वृषभिर्वराहैः घर्मस्वेदेभिर्द्रविणं व्यानत ब्रह्मणस्पतेरभवत् यथावशम् सद्यो मन्युर्महि कर्मा करिष्यथाः योगा उदाजत्सा दिवे विचा भजत महीवरिति शशवसा सरत्पृथक् इन्धानो अग्निं वनवद्वनुष्यताः कृतब्रह्माशु सुभद्रातः व्यहिता जातेन जातमतिश्रिप्रसधुंसते यय्युजं कृणुते ब्रह्मणस्पतिः ब्रह्मणस्पते सुयमस्य विश्वाः रायस्यामरथ्यो विवस्वताः वीरेषु वीराघुम् उपगृह्धिनं स्वम् यदीशानो ब्रह्मणा वेशिमीहवम् स ईजनेना सविसा सजन्मना सपुत्रैर्वजं भरते धनान्रिभिः देवानं यः पितरमाविवासति श्रद्धामना हविषा ब्रह्मणस्पतिम् शिवसंकल्प सूक्तम् यज्जाग्रतो दूरमुदैति दैवं तदु सूक्तस्य तथैवैति दूरं गमं ज्योतिषां ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः सत्पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तर्मृतं प्रजासु
यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुसारथिरश्वा आनिवयन्मनुष्यान्ने नियतेभिषुभिर्वाजिन इव हृत्प्रतिष्ठं यज्जिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सिदसादनम्। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन्ने अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुराय स्पोषाय जमानस्य सन्तु। ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य संगथे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्रा अक्षरा परमे व्योमन्ने। ॐ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। ॐ अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुंसि जिन्वती स्योना पृथिवी भवान् वृक्षरा निवेशनी यच्छानश्चर्म सप्रथा आह क्षेत्रस्य पतिना वयगुं हितेनेव जयामसि गामश्वं पोषयित्वा सनो मृडाति दृशे। ॐ अधिदेवता प्रत्यधिदेवता सहिताय अंगारकाय नमः। ॐ उद्बुद्ध्य स्वाग्ने प्रतिजागृहे
मातरं युवान् मन्वाता गुंसि त्वयि तन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो ज्ञप्रे स्थो विष्णो स्यूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ बृहस्पते अतियदर्यो अर्हा आद्युमद्विभाति क्रतुमज्जनेषु यद्दिद्दयच्च वसर्त प्रजात तदस्मातु द्रविणं देहि चित्रम् इन्द्रमरुत्व इह पाहि सोमै यथा शार्याते अपि वस्सु तस्य तव प्रणीति तव शूरशर्मन्नाभिवासन्ति कवयस्यु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसिमतः सुरुचो वेन आवह सबुध्निया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवह ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ प्रवशुक्राय भानवे भरध्वम् हव्यं मतिं चाग्नये सुपूतम् यो दैव्यानि मानुषा जनुगुंषि अन्तर्विश्वानि विद्मना जिगाति इन्द्राणि मासु नारिषु सुपत्नी महमश्रवम् नह्यस्या अपरञ्चन जरसा मरते पतिः इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयगुस्यां पतयोरयीणाम् इमय्यमप्रस्तरमाहि सिदाङ्गिरोभिः पितृभिः संविदानः आत्वा मन्त्राः कविशस्ता वहन्त्वेना राजन् हविषा मादयस्व ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदुति सदा वृधः सखा कया सचिष्ठया वृता आयङ्गः कृष्णिरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्सुवः यत्ते देवी निरृतिराबबन्धदामग्रीवास्वविचर्त्यम् इदन्ते तद्विश्याम्यायुषो न मध्या दथा जीवः पितुमधिप्रमुक्तः ॐ अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः ॐ केतुं कृण्वन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजायथाः ब्रह्मा देवानां पदविः कविनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्राणागुं स्वधीतिर्वनानागुं सोमः पवित्रमत्येतिरे भन्ने सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् चन्द्रं रयिं पूरुवीरं बृहन्तं चन्द्रचन्द्राभिगृणते युवस्व
देवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः। आदित्यादि नवग्रह देवता